श्रीखण्डं चन्दनं वेद्यं गण्डातिमनोहरं विलेपनश्रेष्ठचन्दनं प्रतिक्रियतां समर्पयामि समर्पयामि। अक्षरां समर्पयामि विपुलपुष्पं ओम काला काला करो हरि गर्भानो दिवे गुरु सहस्रे समान হৈ গ'ল। কৈ দিয়ক কেনেকুৱা লাগিছে? ভাল লাগিছে। আৰু আমাৰ আপোনালোকৰ ভাষাত কওক, আপোনাৰ ভাষাত কওক, আপোনাৰ ভাষাত কওক। ভাল মানে शिव मन्दिर हामीहरूको राम्रो छ, राम्ररी पूजा आजा हुन्छ। गुरुजी आउनुभयो, गुरुजीले अब पूजा गर्नुहुन्छ। सबैमा शिव मन्दिरको पूजा गर्छौँ। परम देहि परम प्राण परम गतिं निवेद्यं निवेदयामि निवेद्यन्ते आचमनं समर्पयामि ऋतुफलं समर्पयामि। फल छन् एउटा गोटो फल लगाइदिनु। इदं फलं मया स्थापितं व्रतस्तवः तेन मे सबलाद्वापि भवेत् जन्मनि जन्मनि। ऋतुफलं समर्पयामि। दक्षिणा लगाइदिनु। सबै भक्तिमा व्यचनं करो ईप्सितं विपरं देहि परत्रां च परं गतिम्। इदं फलं मया देव स्थापितस्तवः तेन मे सबला पापे भवेत् जन्मनि जन्मनि। दक्षिणां देव सहितं यथा भक्ति निवेदितम् अनन्तफलनामेन अतः शान्ति प्रयच्छ मे। चतुर्वेद सहित अपापतिवरुणाय नमः। नैवेद्यं निवेदयामि। महादधौ उत्पन्नो तथा कुम्भ विद्युतो विष्णुना स्वयं। त्वयेते सर्वतीर्थानि त्वयि सर्वे प्रतिष्ठिता त्वयि तिष्ठन्ति सर्वेऽपि यथा कामफलप्रदा। तत्प्रसादमिहं पूजा कर्तव्यः जलोद्भव सान्निध्यं कुरु मे देवा प्रसन्न भव सर्वदा। ॐ अपां नमः। ऋग्वेदादि चतुर्वेदः सहित श्री शिवकलशाय नमः। अब वरण ब्राह्मणो ब्रह्मवर्चसे जायता महाराष्ट्रे राजन्या सूर्यज्योतिव्याधि महारथो जायता लोके धेनुर्मूढनड्वानास सप्तिः पुरन्दिर्योगादिसौरतेष्टाः सभये जुगसर्वान् जायता निकामे निकामायनः प्रसन्न फलवतिरोपदयः पचन्तां योगक्षेमो नः कल्पताम्। ॐ नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ॐ तत्सदं विष्णुः विष्णुः विष्णुभ्यः संकल्प सिद्धिकामनायाः फाल्गुनमासे शुभे कृष्णे पक्षे त्रयोदश्याम् उपरि चतुर्दश्यायां शुभपुण्यतिथौ गुरुवासरान्वितायां शेषेषु ग्रहेषु यदा यदा ग्रहेषु राशिस्थितेषु सत्सु एवं ग्रहगणविशेषण विशिष्टायाम् अद्य विशेषतः महाशिवरात्रि पर्वणि करिष्यमाणः भरद्वाजस्य गोत्रोत्पन्नोऽहम् पेडुप्रसाद सपत्नी सहितोऽहं सपरिवार सहितोऽहं सर्वेषां जखराबन्धवाग्जान सहितोऽहं प्रतिनिधिभूतोऽहं करिष्यमाणः श्री सामसदाशिवस्य पूजन अर्चन वन्दन अभिषेकादि कर्मण साङ्गदासिद्ध्यर्थं कर्मसाध्याधिकार प्राप्ति कामनायः कौशिक ऋषिगोत्रोत्पन्नस्य मनुष्पुनर्देव ब्राह्मणाय इदं वरणीय द्रव्य यज्ञोपवीत वस्त्र तण्डुल सहित तुभ्य अहं सम्प्रददे। साधु। जे इच्छा लाग्छ। ॐ नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ॐ मधुपातारिताय मे मधुक्षरन्ति सिन्धवः माद्भिर्नः सन्तः मधुनतमुतो वसो मधुमुपार्थिवगुरजः मधुचोरसुनः विनामस्तु मातृगावो वरन्तु नः। ॐ मधु ॐ मधु ॐ मधु स्नानं समर्पयामि। अब फेरि जल। जल दिएको ले पर्नु। सुदूरस्नानं समर्पयामि श्री साम्बशिवाय नमः। गिलास त दिँदैन, आधी हालिदिन्छ। अब चिनी लगाएको छैन होला नि? चिनी छैन। चिनी लगाएको छैन, मजाले हातले घोटेर सफा गर्छ। त्यहाँ होइन, चिनी लगाइदिनु, चिनी त हातैले लगाइदिनु। चिनी उमारिदिनु नि। दुनाले लगाएर चाहिँ हातले ततो सर्गरस्नानम् ॐ अपागं रसमुद्वेषं शुद्धे समाहितं अपागं रससुजोरसपापगृणान् गृहीत्वा शुक्राय सङ्गृह्णामे गते यतसमम्। सर्गरस्नानं समर्पयामि। पुनः सुखोदकस्नानं। ॐ शुक्रबालः सर्वसुखबालो मणिबालनाशनः श्वेतः श्वेताक्षोरुरते रुद्राय वसुते कर्णज्याम अपरिता रुद्रा नमो रूपाः पाञ्जन्याः। सुखोदकस्नानं समर्पयामि। अब पञ्चामृत। शुद्धोदकस्नानं ते महाभिषेकस्नानम्। अब ऊ त श्रृङ्गीमा दुध लगाउनु, तर ऊ त खाने एउटा श्रृङ्गी अघि मोहनलाई राखिदिनु। ॐ नमः शिवाय भन्न सबैले। ॐ नमः शिवाय, ॐ नमः शिवाय, ॐ नमः शिवाय, ॐ। ओम नमः शिवाय ओम नमः शिवाय हर हर भोले नमः शिवाय गंगाधराय शिव गंगाधराय हर हर भोले नमः शिवाय नमः शिवाय नमः शिवाय हर हर भोले नमः शिवाय नमः शिवाय नमः शिवाय हर हर भोले नमः शिवाय। हरि ओम। नमस्ते रुद्रवन्यभूतैकदे नमः बाहुभ्याम्बुदने नमः जाते रुद्रशिवात्मनो विभोरापापमाशिनी नयानस्तन्वासं नभया गिरिजन्माधिजागतेः जामि गङ्गे विवर्गधरे शिवाङ्गिरसमाङ्गमाहि वंशेः पुरुषाञ्जात शिवे नवदसात्वा गिरिसाक्षा वदामसि जतानः सर्वविजगदेक्ष्मगुं सुमना असत अद्यभूतनिवृत्ता प्रथमोनेभ्योऽधिगः अहिंस सर्वाञ्जं वयश्च दाश्च धातुभाञ्जो धराचेः पराशुभ असौजस्ताम्रो अरुणो तव बृहस्पतिः जय जैनगुरुद्रा अभितो दक्षिसुताः सहस्रशो वैखातुभेद ईमहे असौजो बसपतिनीलग्रीवोऽभिलोहितः उदैनं गोपा अधिसन्नधिसन्नुदहार्यः सदृष्टौ प्रणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेरुगे अधो जय अससत्वानो हन्तेभ्यो परं नमः प्रवञ्चधन्वरसमभयोराज्यरजाम् जास्तते हस्तैकवः पराता भवो भव विजन्नलो भवविनो विशल्या बाणवाकुत मणे सन्न्यसजाइकभाभुरसनिखङ्गरिः जाते हे चरणे दुष्टमहस्ते भवो भवे नमो मयास्मान् विश्वस्तमयक्ष्मया परिभुज परितेरन्वनो हे तिरस्मान् विरस विश्वतः अधो जैगुनिष्टवारे अस्मान् विदेहि तम् अवदत्यदर्शकं सहस्राक्षसते गुणे विशिष्य सर्व्याणां शिवो नः सुबला भव नमस्त आयुधाय नाथाय विष्णवे सुभाभ्यां मुदते नमः बाहुभ्यं नवधनवने मानो महन्तमुदमानो अगपद्मानौक्षन्तमुदानौषितं मानो भवेः पितरं बोधमातरं मानः प्रियास्तन्नो रुद्रनेनिकः मानसोकेतनये मान आयभिमानो भवानो अश्वे कुरीरिकः मानः पदेन हरिमन्तः सनविद्वाहवामहे ॐ नमः सम्भवाय समयोद्भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सबैले सागो नारियल लगाइदिनु। तपाईँ निक्लिनु त। हरिः ॐ ॐ नमः शिवाय। होइन, लोटाले नि बोलाउनु, श्रृङ्गीमा। लोटाले लगाइदिनु नि सिङ्गीले त। भयो सिङ्गीको काम। होइन, यसरी माथिबाट खनायो भने त्यसमा। ओम हर हर बोले नमो शिवाय। दुईटैमा धोएर। पानी लिएर पनि खान्थ्यो। हर हर बोले नमो। नमः शिवाय। ओम नमो हिरण्यवाहने श्रीधामे दिशान्तिपदे नमो नमः। वृषभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। षष्ठ्यञ्जलाय देवीमते पदे नमपते नमो नमो हरिकेशाय पवेन्द्रे पुष्पाणां पतये नमो नमः। पौरुषाय व्याधिरेणानां पतये नमो नमः। ववशेने विरहां पतये नमो नमः। श्रुताय हन्ते पतये नमो नमः। लोहिताय सर्वे पुष्पाणां पतये नमो नमः। भगवद्देवाधिपताय गणेनां पतये नमो नमः। मङ्गलेमाय पुष्पाणां पतये नमो नमः। उच्चैर्गोपाय क्रन्दय देवदीनां पतये नमो नमः। कृष्णाय दयानाय सुतनां पतये नमो नमः। रामाय विद्याधनाभ्याधिनीनां पतये नमो नमः। निसङ्गिरगुणास्तेनानां पतये नमो नमो। निकोरविपञ्चनाय रक्षणानां पतये नमो नमो। पञ्चदस्तायोनां पतये नमो नमः। निगङ्गर इगदिवदे तस्कराणां पतये नमो नमः। शिखा इभ्यो मुख्यत्वमुसुतां पतये नमो नमो। जगन्तानां पतये नमः। नमो श्रीगिरे गिरिधराय कुरुञ्चानां पतये नमो नमः। गोत्रधन्वाय वृषभो नमो नमः। तमवानेभ्यः प्रभुदलाने वृषभो नमो नमः। आयुधभ्यो वृषभो नमो नमो। विष्णुभ्यो नमो नमः। स्मभ्यो जाग्र वृषभो नमो नमः। शयानेभ्य आसीने वृषभो नमो नमः। तिष्ठभ्यो धामभ्यसभो नमो नमः। सवाभ्यः सवापति वृषभो नमो नमः। स्वेभ्यो वृषभो नमो नमः। आभ्याधिनेभ्यो दिविदन्तिवृषभो नमो नमः। उमराभ्यसभो धन्यवृषभो नमो नमः। गणभ्यो गणपतिवृषभो नमो नमः। प्राणभ्यो प्राणपतिवृषभो नमो नमो। वृषेभ्यो वृषपतिवृषभो नमो नमो। विरूपेभ्यो विश्वरूपे वृषभो नमो नमः। सेनाभ्यः सेनानि वृषभो नमो नमः। रतिभ्यो अर्धे वृषभो नमो नमः। चतुर्भ्यः सङ्ग्रहेभ्यो वृषभो नमो नमः। महाभ्यः अर्धे वृषभो नमः। नमस्तपत्रे वृषभो नमो नमः। कुमारेभ्यः कर्माणे वृषभो नमो नमः। निगादेभ्यः पुरुषे वृषभो नमो नमः। सतिभ्यः भृगये वृषभो नमः। सभ्यः सपति वृषभो नमो नमः। भवाय वृषाय च नमः। सर्पाय च वसुधाय च नमः। नीलग्रीवाय च शशिगन्धाय च नमः। पवनराय कृष्णकेशाय च नमः। सहस्राक्षाय च सर्वभद्रे च नमो। विनिश्चयाय च जगदीशाय च नमो। वीरसमाय च कुमते च नमो। रूपाय च वामनाय च नमः। शिष्याय च नित्याय च नमः। आसनेशाय च नमः। भोग्याय च वसन्याय च नमो। नारायणाय च दिव्याय च नमः। ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय च अपरजाय च नमो। मध्यमाय च प्रथमाय च नमो। जगत्याय च लक्ष्म्याय च नमः। सभ्याय च प्रतिसभ्याय च नमो। जम्याय च सन्ध्याय च नमः। श्लोक्याय च वसन्ध्याय च नमः। भूयाय च धन्याय च नमो। धन्याय च दक्षाय च नमः। शिवाय च शिवाय च नमः। सुमेधाय च शूराय च नमः। शूराय च सुमेधिने च नमः। किल्बिने च कमदिने च नमः। कर्मणे च बलोधिने च नमः। भूताय च सेनाय च नमो। सुन्दर्याय च हरण्याय च नमो। विष्णवे च प्रविशाय च नमो। दिगम्बरे च विमले च नमः। तीक्ष्णे च विधिरे च नमः। स्वायुधाय च सुगन्धुरे च नमः। तुल्याय च सुख्याय च सत्याय च नमः। नादेयाय च गुप्त्याय च नमः। वट्याय च विद्याय च नमः। स्तम्भ्याय च मेघ्याय च विद्याय च नमः। वक्याय च वक्याय च नमः। वात्सलाय च वात्सलाय च नमः। सोमाय च रुद्राय च नमः। सन्तमे च पशुपतये च नमः। उग्राय च भीमाय च नमः। उग्रेपराय च दूरेपराय च नमः। हन्त्रे च हनीयसे च नमः। वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः। संभवाय च पयोभवाय च नमः। शङ्कराय च महेश्वराय च नमः। शिवाय च शिवकराय च नमः। पार्थाय च वाक्याय च नमः। पार्वत्याय च रक्ष्याय च नमः। लोक्याय च लोक्याय च नमः। ओक्याय च सुख्याय च नमः। पर्णाय च पर्णसनाय च नमः। उग्रमाणाय च विघ्नते च नमः। आग्नेयाय च प्रविदते च नमः। इन्द्रदल्पदशमो नमो नमो। भागिरिकेभ्यो देवानां भूतेभ्यो नमो। विचलकेभ्यो नमो। विचलकेभ्यो नमः। आनिर्हतेभ्यः ग्रामे अन्तसस्पदे दरिद्रनीललोहित आसं प्रजानां मेघां पशूनां माभेर्माणं विमोचनः। किञ्चनामवत इमा रुद्राय वशे भवग्नेच्छयनीयाय प्रयत्पदे मयनीः जगासमजगने चतुष्पदे विषं पृष्ठं ग्रामे अस्मिन् ललादुरं जाने नमोऽस्तु रुद्रेभ्यो जय दिविजे कामर्थगुवः देभ्यो विसुराजे वसवचिनां समृते च सत्ये च वसत्वाः देभ्यो नमस्ते न वन्दते न प्रलयन्ते जन्तिको जसरोदेश जमे काञ्जं मे तन्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जय कामातनिकवः देभ्यो विसुराजे वसवचिनां दश प्रदेश वसत्ये च वसत्वाः देभ्यो नमस्ते न वन्दते न प्रलयन्ते जन्तिको जसरोदेश जमे काञ्जं मे तन्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय कामन्दनिकवः तेभ्यो दश प्राचीन दश दक्षिणा दश प्रदेश दश तेज दश स्वाहा तेभ्यो नमस्तु तेन वन्तु तेन मृडयन्तु ते सन्ति कोजसनो देश जने गञ्जं मे नमः। हरिः ओम्। इदममृत अभिषेकं समर्पयामि। ओं श्री साम सदा शिवाय नमः। सबै लगाइदिनु। त्यो विजयको आयो। হ'ব দিয়ক। नमः। तत् ब्रह्म पूजनम्। ओम आद्रवं ब्रह्मणो ब्रह्मवती सीताय महाराष्ट्र राजेन्द्र ओम प्रजापति सहिताय ब्रह्मणे नमः। सर्वजात गणाकृत पुष्पं समर्पयामि। नमस्कार। तत् संकल्पः ओम तत्सदं विष्णुः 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 उपरि चक्रणस्यां शुभपुण्यतिथः अद्यः शुक्रवासरान्विताय सपत्नी सपरिवार सहितोऽहं सर्वेषां ग्रामवासीनां प्रतिनिधिभूतोऽहं करिष्यमाणसे अद्यः शिवरात्रि दिवसे श्री सामसदाशिवस्य पूजन अर्चन वन्दन अभिषेकादि कर्मण सागता सिद्ध्यर्थं तथा च हस्तगतः तिल तण्डुल घृत यव मिश्रितः हवनद्रव्यद्वारा श्री सामसदाशिवस्य अष्टोत्तरशत हवनं कर्मण संगता सिद्ध्यर्थं प्रजापतिदैवतम् इदं संकल्पवाक्यं च अहं वयं करिष्यामहे। हरिः ओम्। ओम संकल्प सिद्धिर्भवतु शुभं भवतु। गणपतये नमः। अग्नि को पूजा कर दियो। ओम अग्नये नमः। अग्निं प्रज्वालितं वन्दे जातवेदहुतासनं सुवर्णपर्णं प्रवृत्ते दुर्यस्ततः। ओम अग्नये नमः। सर्वोपचारगन्धाक्षपुष्पं च समर्पयामि। नमस्करोमि। हजुर। ओम इन्द्राय स्वाहा इदमिन्द्राय नमः। सबै तल झर्छ। यहाँ खोल्नु। दिदी तपाईँ ओम अग्नये स्वाहा इदमग्नये नमः। ओम भूस्वाहा इदं सोमाय नमः। तपाईँ ओम इदं विष्णु विचक्रमे द्रेणानि धवे पदं समोत्सुतां गुंसुरे स्वाहा इदं विष्णवे नमः। ओम नमो गणेभ्यो गणपतिभ्यो नमो नमो प्राप्तेभ्यो प्राप्तपतिभ्यश्चवो नमो नमो कृष्णेभ्यो कृष्णेभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः स्वाहा। नमः ओम नमो देव्यै महादेव्यै शिवाय सततं नमः। देव्यै स्वाहा। हरि ओम आकाशाय स्वाहा। ओम नमः संभवाय नमः। त्यसरी बोल्छ नि, त्यसरी बोल्छ। नमः शिवाय विरुद्राय स्वाहा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनं प्रत्यमुक्तियमामृतात् स्वाहा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनं प्रत्यमुक्तियमामृतात् स्वाहा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनं प्रत्यमुक्तियमामृतात् स्वाहा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनं प्रत्यमुक्तियमामृतात् स्वाहा। माटो झाल्नु पर्ने थियो होला। स्वाहा। सूर्यादि नवग्रह हरिः ओम ओम सूर्याय स्वाहा। ओम इमं देव असमग्रगुं महते सत्राय महते ज्येष्ठाय महते जानराजाय कृष्णाय एवं उपकरण विशेष सुवस्नागुं ब्राह्मणागुं राज ओम सूर्याय स्वाहा। ओम अग्ने ओम মই য'তে যাওঁ সেইটো মানুহে হৈ যাওঁ। মই ভাবিছিলোঁ এই ইয়াৰ পৰা আছিল প্ৰথমতে। মই যিটো হেৰিয়লৈকে যাওঁ তেনেকুৱা মানুহৰ লগতে লাগে বুলি কওঁ। কিবা কথা পাতি আহিছে যে মানুহ মানুহ নেপালী ন। ओम कया नसित आवृत्ति सदातः कया सचिस्तया कृतं राहवे स्वाहा। ओम राहवे स्वाहा इदं राहवे नमः। ओम केतु केतवे पेशो मध्य अपे ससे समस्मृतिदायकं केतवे स्वाहा। ओम केतवे स्वाहा इदं केतवे नमः। ओम ईश्वराय स्वाहा। ओम उमाय स्वाहा। कृष्णाय स्वाहा। विष्णवे स्वाहा। ब्रह्मणे स्वाहा। इंद्राय स्वाहा। स्वाहाय स्वाहा। वृन्दाय स्वाहा। अग्नये स्वाहा। अभ्यो स्वाहा। ओम्ये स्वाहा। विष्णवे स्वाहा। स्वाहा सर्पेभ्यः स्वाहा स्वाहा ब्रह्मणे स्वाहा स्वाहा अग्नये स्वाहा स्वाहा अग्नितये स्वाहा स्वाहा वरुणाय स्वाहा स्वाहा वायवे स्वाहा स्वाहा सोमाय स्वाहा स्वाहा ईशानाय स्वाहा स्वाहा ब्रह्मणे स्वाहा स्वाहा अनन्ताय स्वाहा स्वाहा ॐ केशवाय स्वाहा स्वाहा नारायणाय स्वाहा स्वाहा माधवाय स्वाहा स्वाहा ॐ गोविन्दाय स्वाहा स्वाहा ॐ विष्णवे स्वाहा स्वाहा ॐ मधुसूदनाय स्वाहा स्वाहा ॐ त्रिविक्रमाय स्वाहा स्वाहा ॐ वामनाय स्वाहा ॐ भारभ्य स्वाहा ॐ नदिभ्य स्वाहा ॐ योगेभ्य स्वाहा ॐ करणेभ्य स्वाहा ॐ इष्टदेवताय स्वाहा ॐ कुलदेवताय स्वाहा ॐ कुलदेव्यै स्वाहा ॐ सर्वेभ्य देवेभ्य स्वाहा ॐ सर्वहोमपूर्णेभ्य स्वाहा ॐ कामाक्षरेभ्य स्वाहा ॐ शुक्रेश्वराय स्वाहा सिद्धेश्वराय स्वाहा ॐ गुप्तेश्वराय स्वाहा ॐ उमानन्दाय स्वाहा ॐ आत्मरादेव्यै स्वाहा ॐ हनुमदेव्यै स्वाहा ॐ बालेश्वराय स्वाहा ॐ कामदानाय स्वाहा स्वाहा ॐ आशीर्वादानाय स्वाहा स्वाहा ॐ वेङ्कटेशाय स्वाहा स्वाहा ॐ दुर्गादेव्यै स्वाहा स्वाहा ॐ कालीदेव्यै स्वाहा स्वाहा ॐ शनैश्चराय स्वाहा स्वाहा ॐ सर्वदेवस्थानदेवाय स्वाहा स्वाहा ॐ सर्वहोमपूर्णाय स्वाहा स्वाहा ॐ आकाशे निगम भूतले पातले यल्लिङ्गानि सर्वलिङ्ग नमस्तुते स्वाहा स्वाहा देश देशे रुद्राय स्वाहा स्वाहा रुद्रप्रियाय स्वाहा। लु भयो, अब चाहिँ गर्दैन, एकछिन फोन आउँदिरहेको थियो, राख्नु तपाईँ। ब्रह्मा मुरारे पुरांतकारे भालो शशि भूमि सुतो घोष सर्वे ग्रहा शान्तिकरावन्तु कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवान् चरे फूल चरे पान चरे मेवा पान चरे फूल चरे मेवा पान चरे फूल चरे हार चरे मेवा रजुअन का भोग लगे संत करे सेवा रजुअन का भोग लगे संत करे सेवा जय गणेश देवा माता जगी पार्वती पिता महादेव जय गणेश देवा माता जगी पार्वती पिता महादेव एक दंड दयावंत चार भुजधारी एक दंड दयावंत चार भुजधारी मन भज शिवा भोले भोले शिव हरे चतुरानन पंचानन राजे पंचानन राजे। Hare Hare.